अथ एकविंशोऽध्यायः ॐ स्वाद्येन्ता अस्वादुना तीव्रां तीव्रेणामृता अमृतेन मधुमतीं मधुमता सृजामि सज्ञे सोमेन सोमो अस्यस्मिभ्याम् वच्चस्व सरस्वत्यै वच्चस्वेन्द्राय सुत्राम् ने वच्चस्व परीतोषिञ्चता सुतज्ञे सोमो यवुत्तमज्ञे हविः दधन्वायो नर्यो अप्सन्तरा सुषावसो ममद्रीभिः वायोः पूतः पवित्रेण प्राङ् सोमो अतिद्रुतः इन्द्रस्य युज्यः सखा वायोः पूतः पवित्रेण प्रत्यङ् सोमो अतिद्रुतः इन्द्रस्य युज्यः सखा पुनातीते परिश्रुतज्ञे सोमज्ञे सूर्यस्य दुहिता वारेण शश्वतातना ब्रह्मक्षत्रम् पावते तेज इन्द्रियज्ञे सुराजा सोमः सुत आसूतो मदाय शुक्रेण देवदेवता पिबृद्धिरसेनान्मै यजमानाय देहि कुविदङ्गयवामन्तो यवञ्चिद्यथा दान्त्यानुपूर्वम् वियूय इहेहैषाम् कृणहि भोजनानि ये बर्हिषो नमा भुक्तिन्न जग्मुः उपयामगृहीतोऽस्यस्मिभ्याम् त्वा सरस्वत्यै यत्रेन्द्रायत्वा सुत्राम्णे एष तेजोनिस्तेजसे त्वा वीर्यायत्वा बलायत्वा नानाहिवाम् देवहीतज्ञे सतस्कृतम् मासज्ञे शिक्षाथाम् परमे व्योमन् सुरा त्वमसि सुष्मिणी सोम एष मामाहिज्ञसीस्वायोनिमाभिसन्ति उभयामगृहीतोऽस्यास्मिनम् तेजः सारस्वतम् वीर्यमयीन्द्रम् बलम् एष तेजो निर्मोदायत्वानन्दायत्वा महासेत्वा तेजोऽसि तेजो मयि देहि वीर्यमसि वीर्यम् मयि देहि बलमसि बलम् मयि देह्योजोऽस्योजो मयि देहि मन्युरासि मन्युम् मयि देहि सहोऽसि सहो मयि देहि या व्याघ्रम् विशूचिको भौरुकम् च रक्षति श्येनम् पदत्रिणग्सिग्रहग्रहेमम् पात्वग्रहसः यदा आपिपेश मातरम् पुत्रप्रमोदितोधयन् एतत्तदग्ने अनृणो भवाम्यहतौ पितरौ मया सम्पृचस्थसम् मा भद्रेण पृङ्क्ता विपृचस्थविमा पापेण पृङ्क्ता देवायज्ञमातन्वत भेषजम् विषजास्विना वाचा सरस्वती भिषगिन्द्रायेन्द्रियाणि दधातः ईक्षायै रूपज्ञे दृष्ट्वाणि प्रायणीयस्य तोक्मानि क्रयस्य रूपज्ञे सोमस्य राजाः सोमाग्ने सवो मधु आतिथ्यरूपम् मासारम् महावीरस्य नग्नहुः रूपमोपसदा मे तत्तिस्रो रात्रीसुरासूता सोमस्य रूपम् क्रीतस्य परिश्रुत्परिषिच्यते अस्मिभ्याम् दुग्धम् वेषजमिन्द्रायीन्द्रज्ञे सरस्वत्या आसन्ध्यै रूपग्राजा सन्ध्यै वेद्यै कुम्भीसुराधानी अन्तार उत्तरवेद्या रूपम् कारोतरोऽभिषक्
वेद्या वेदि समाप्यते बर्हिषा बर्हिरिन्द्रियम् यूपेन यूप आप्यते प्रणीतो अग्निरग्निना हविर्धानं यदश्विनाग्नेर्धं यत्सरस्वती इन्द्रायीन्द्रग्ने सदस्कृतं पत्नीशालङ्गार्हपत्यः प्रैषेभिः प्रैषाणा अप्नोत्याप्रीभिराप्रीर्यज्ञस्य प्रयाजेभिरनुजाजान्वा षट्कारेभिराहूतीः पशुभिः पशूना अप्नोति पुरोलासैर्हवीग्रश्या छन्दोभिः साविधेनीर्याज्याभिर्वषट्कारान् धानाकारम्भः सक्तावः परीवापः पयोदधि सोमस्य रूपग्रहविष आमिक्षा वाजीनम् मधु धानानाग्रूपम् कुवालम् परीवापस्य गोधूमाः सक्तूनाग्रूपम् बदारमुपवाकाः करम्भस्य पयसो रूपं यद्यवा दध्नो रूपं कर्कन्धूनि सोमस्य रूपं वाजीनग्ने सौम्यस्य रूपमामिक्षा आश्रा भयेति स्तोत्रिया अप्रत्याश्रावो अनुरूपः यजेति धाय्या रूपं प्रागाथाये यजामहाः अर्धर्चैरुक्ताना अग्नेरूपम् वदैरा अप्नोति निविदाः प्रणवैः शस्त्राणा अग्नेरूपम् पयसा सोम आप्यते अश्विभ्याम् प्रातः सवनमिन्द्रेणैन्द्रम् माध्यम् दिनम् वैश्वदेवग्ने सरस्वत्या तृतीयमाप्तग्ने सवानम् वायव्यैर्वायव्या अन्याप्नोति सतेन द्रोणकलशम् कुम्भेभ्यामम् भृणौ सुते स्थालीभिस्थालीरा अप्नोति यजुर्भिराप्यन्ते ग्रहाग्रहै स्तोमाश्च विष्टूतीः छन्दोभिरुक्ता शस्त्राणि साम्नावभृत आप्यते इलाभिद्भक्षाणा अप्नोति सोक्तवाकेनाशिषाः संयुना आपत्नी संयाजान् समिष्टयजुषा आसग्रस्थाम् व्रतेन दीक्षामा अप्नोति दीक्षया अप्नोति दक्षिणाम् दक्षिणा श्रद्धामा अप्नोति श्रद्धया आसत्यमाप्यते एतावद्रूपं यज्ञस्य यद्देवैर्ब्रह्मणा कृतम् तदेतत्सर्वमाप्नोति यज्ञेऽसोऽत्रामणिसुते सुरावन्तम् बर्हिषदज्ञे सुवीरै यज्ञज्ञहिन्वन्ति महिषा नमोभिः दधाना सोमं दिवि देवता सुमदेवेन्द्रं यजमाना स्वर्गाः यस्ते रसस्संभृतवोषधीषु सोमस्य सूक्ष्मसुराया सुतस्य तेन जिम्बयजमानं मदेन सरस्वतीमस्विना इन्द्रमग्निम् यमस्विना नमुचेरासुरा दधि सरस्वत्यसूनोदिन्द्रियाय इमन्तग्ने शुक्रम् मधुमन्तमिन्दुग्ने सोमग्ने राजानमिह भक्षयामि यदत्र रिक्तग्ने रसिनः सुतस्य यदिन्द्रो अपि गच्छतीभिः अहम् तदस्य मनसा शिवेन सोमग् राजानमिह भक्षयामि पितृभ्यस्वधायिभ्यस्वधा नमः पितामहेभ्यस्वधायिभ्यस्वधा नमः प्रपीतामहेभ्यस्वधायिभ्यस्वधा नमः
अक्षं पितरोमि मदन्त पितरोति तृपन्त पितराः पितारस्सुम्भध्वम् पुनन्तो मा पितरः सोम्यासः पुनन्तो मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण सतायुषा पुनन्तो मा पितामहाः पुनन्तुः प्रपितामहाः पवित्रेण सतायुषा विश्वमायुर्व्यश्नवै अग्न आयोऽघ्नशिपवस आसुवोर्जमिषञ्चनः आरेवाधस्मधुच्छुनाम् पुनन्तो मा देवजनाः पुनन्तु मनसा धियाः पुनन्तु विश्वा भूतानि जाता वेदः पुनीहिमा पवित्रेण पुनीहिमा शुक्रेण देवदीर्घ्यात् अग्नेत्कृत्वा क्रतुग्रनु यत्ते पवित्रमच्युष्यग्ने वितातमन्तरा ब्रह्मतेन पुनातु मा पवामानस्सो अद्य नः पवित्रेण विचर्षणिः यः पोता स पुनातु मा उभाभ्याम् देवसवितः पवित्रेण सवेन च माम् पूनीः विश्वताः वैश्वदेवी पूनती देव्यागाद्यस्यामि मा बह्वस्तन्वोऽभीतपृष्ठाः तयामदम् प्रस्तधमादेषु भजग्रस्यामपतयोरयीणाम् ये समानाः समानसः पितरोऽयमराध्ये तेषाल्लोकस्वधानमो यज्ञो देवेषु कल्पताम् ये समानाः समानसो जीवा जीवेषु मामकाः तेषाग्रश्रीयर्मयि कल्पतामस्मिल्लोके सतज्ञसमाः द्वे श्रुतीयाशृणवम् पितॄणामहम् देवानामुतमर्त्यानाम् ताभ्यामिदम् विश्वमे दत्समेति यदन्तरा पितरम् मातरम् च इतग्नेहविः प्रजननम् मे अस्तु दशा वीरग्ने सर्वागणग्रस्वस्तये आत्मसनि प्रजासनि वसुसनि लोकसंज्ञाभयसनि अग्न्यः प्रजाम् बाहुलाम् मे करोत्त्वन्नम् पयोरेतो अस्मासु धत्ता उदीरतामवरमुत्परा समुन्मध्यमा पितरः सोम्यासाः असंयीयुरवृकारिरज्ञास्ते नो वन्तु पितरो हवेषु त्वग्नेऽमप्रचीकितो मनीषा त्वग्नज्येष्ठमनूने शिवन्था तव प्रणीति पितरो न इन्दो देवेषु रत्नामभजन्त धीराः तया हि नः पितरः सोमपूर्वे कर्माणि चक्रुपावमानधीराः वन्वन्नवातः परिधीज्ञेरपोऽन्नो वीरेभिरस्वैर्मघवा भवानः त्वज्ञे सोमपितृभिः संविधानो नद्या वा पृथिवी आततन्था तस्मै ईत इन्दो हविषा विधेम वयग्रस्यामपतयोरयीणाम् बर्हि सदः पितरवोत्तर्वागिमावो हव्या च कृवाजुषध्वम् आगता वा सा सन्त मेनाथा नः सय्योरपोदधात उपाहूता पितरः सोऽन्यासो बर्हिष्येषु निधिषु प्रियेषु आगमन्तु त इह श्रुवन्त्वधिग्ब्रुवन्तु देवन्त्वस्मान्
आहं पितृन्सु विदत्ताऽऽ अवित्सिनपादं च विक्रमानं च विष्णोः बर्हिषदो ये सुधया सुतस्य भजन्त वित्तस्त इगागमिष्ठाः अग्निष्वात्ता पितरयेह गच्छत सदः सदः सदत सुप्रणीतयः अत्ता वीग्नेषि प्रयतानि बर्हिष्यथारयिज्ञ सर्ववीरं दधातन आयन्तु नः पितरः सोम्यासोऽग्निष्वात्ता पतिभिर्देवयानैः अस्मिन् यज्ञे सधया मदन्तोऽधिब्रुवन्तु देवन्तस्मान् ये अग्निष्वात्ता ये अनग्निष्वात्ता मध्ये दिवःसधया मादयन्ते तेभ्यस्वरालसूनीतिमेधाय्यथा वसन्तन्वम् कल्पयाति अग्निष्वात्तान्द्रेतुमतो हवामहे नारासर्गे सोमपीठय्य आसुः तेनो विप्रातः सुभवा भवन्तु वयग्गस्यामवतयोरयीनाम् आचार्यानो दक्षिणतो निषद्ये मै यज्ञमभिगृणीत विश्वे माहिज्ञदिष्टपितर केनचिन्नो यद्वागः पुरुषदाकरामा आसीनासो अरुणीनामुपस्थेरयुन्धत्तदासुषे मह्याय पुत्रेभ्यः पितरस्तस्य वस्वप्रयच्छ तत इहोज्यम् दधात यमग्ने गव्यवाहनत्वम् चिन्मन्यासे रयिम् तन्नागीयद्भिः श्रवायम् देवत्रापानयायुजम् यो अग्निकव्यवाहनपितृन्यक्षादृता वृथाः प्रेदो हव्यानी वोचति देवेभ्यश्च पितृभ्य त्वमग्नैलितो जात वेदो वाढव्यानी सुरभीनी कृत्वी प्रादाः पितृभ्यस्वधयाते अक्षन्नद्धि त्वम् देव प्रयता हवीग्नेषी इदम् पितृभ्यो नमो अस्त्वद्यये पूर्वासोऽयमुपारात ईयुः ये पार्थिवे रजस्यानिषक्ता ये वा नूनग्सु वृजनासु भिक्षु ये चेह पितरो ये च नेहयाग्रश्च विद्मया ऊच न प्रविद्मा तं वेत्थ यदि वेदात वेदस्वधाभिर्यज्ञसुकृतं जुषस्व अधा यथा न पितरः परा स प्रत्नासो अग्नरितमासुषाणाः सुचीदयन्दीधीतिमुक्तसा सक्षामा बिन्दन्तो अरुणीरपौरन् उसन्तस्त्वानि धीमह्युसन्तः समी धीमहि उसन्नो सत आवाह पितृम् हविषे अत्र वे अपाम्फेने ननमुचे शिर इन्द्रोदावत्तयः विश्वायजस्पृथाः सोमो राजामृतज्ञे सुतर्जीषेणाजहान्मृत्यम् ऋतेन सत्यमिन्द्रियम् विपानज्ञे सुक्रमन्ध स इन्द्रस्येन्द्रियमिदम् पयोमृतम् मधु अभ्यक्षीरम् व्यापि भक्कृङ्गा अङ्गिरसो धिया ऋतेन सत्यमिन्द्रियम् विपानज्ञे सुक्रमन्ध स इन्द्रस्येन्द्रियमिदम् पयोमृतम् मधु सोमामध्योऽव्यापि भच्छन्दसाहग्सूचिषत् ऋतेन सत्यमिन्द्रियम् विपानग्नशुक्रमन्धस इन्द्रस्येन्द्रियमिदम् पयोमृतम् मधु अन्नात्परिश्रुतोरसम् ब्रह्माणाव्याविवक्षत्रम् पयः सोमम् प्रजापतिः
ऋतेन सत्यमिन्द्रियम् विपालग्ने शुक्रमन्धसयिन्द्रस्येन्द्रियमिदम् पयोमृतम् मधु रेतोमोऽत्रम् विजाहाति योनिम् प्रविशदिन्द्रियम् गर्भो जरायुणा वृतवुल्पम् जहाति जन्माना ऋतेन सत्यमिन्द्रियम् विपालज्ञे शुक्रमन्धस इन्द्रस्येन्द्रियमिदम् पयोमृतम् मधु दृष्ट्वा रूपे व्याकारोत्सत्यानृते प्रजापातिः अश्रद्धामनृते राधाश्रद्धाज्ञे सत्ये प्रजापातिः ऋतेन सत्यमिन्द्रियम् विपालज्ञे शुक्रमन्धस इन्द्रस्येन्द्रियमिदम् पयोमृतम् मधु वेदेन रूपे व्यापिवत्सुता सुतौ प्रजापतिः ऋतेन सत्यमिन्द्रियम् विपालज्ञे शुक्रमन्धस इन्द्रस्येन्द्रियमिदम् पयोमृतम् मधु दृष्ट्वा पादिश्रुतो रसज्ञे शुक्रेण शुक्रम् व्याभिभत्पयः सोमम् प्रजापतिः ऋतेन सत्यमिन्द्रियम् विपालज्ञे शुक्रमन्धस इन्द्रस्येन्द्रियमिदम् पयोमृतम् मधु शीशेन तन्त्रम् मनसा मनीषिणा पूर्णा सूत्रेण कवयो वयन्ति अश्विना आयज्ञज्ञे साविता सरस्वतीन्द्रस्य रूपम् वरुणाभिषज्यन् तदस्य रूपममृतज्ञे सचीभिस्तिस्रोदृद्देवतास्सज्ञैरवाणोः लोमानिषष्पैयद्बहुधानतोत्माभिस्त्वरस्य माज्ञसमाभवन्नलाजाः तदस्विनाभिषजा रुद्रवर्तनी सरस्वती वयति वेशो अन्तरम् अस्थिमज्जानम् मासारैः कारोतरेण दधतो गवाम् त्वचि सरस्वतीमनसापे सलम् वसुना सत्याभ्याम् वयति दर्शकम् वपुः रसम् परिश्रुता नरोहीतम् नग्नहुर्धीरस्तसारन्न वेम पयासा शुक्रममृतम् जनित्रज्ञसुरयामूत्रा अभ्यनयन्तरेताः अपामातिन्दुर्मतिम् बाधमानावध्यम् वातज्ञसभ्वम् तदारात् इन्द्रः सुत्रा माहृदयेन सत्यम् पुरोल्लासेन सविता जजन यत्क्लोमानम् वरुणाभिषद्यन्मतस्नेवाचीयर्ममेनातिचित्तम् आन्त्राणि स्थालीयर्मधुबिन्वामानागुदाः पात्राणि सुदुघानधेनुः सेनस्य पत्रम् न प्लीहा सचीभिरासन्दीनाभिरुदरन्न माता कुम्भो वा निष्ठुर्जनिता सचीभिर्यस्मिन्नग्रेयोऽन्याम् गर्भो अन्तः प्लाशुर्व्यक्तः सदधारवुत्सो दुहेन कुम्भी सधाम् पितृभ्याः मुखज्ञ सदस्य शिरयुत्सतेन जिह्वा पवित्रामस्विनाशम् सरस्वती च पन्नपायद्विषगस्य वालोऽवस्त्यन्न सेपो हरसातरश्वी अश्विभ्याम् चक्षुरमृतम् ग्रहाभ्याम् चागेन तेजो हविषा आश्रितेन पक्ष्माणि गोधूमैः कुबालैरुतानि पेशो न शुक्रमसीतम् वसाते अभिन्नमेषो नसि वीर्याय प्राणस्य पन्था अमृतोग्रहाभ्याम् सरस्वत्युभवाकैर्व्यानन्नस्यानि बर्हिर्बदारैर्व्यजान इन्द्रस्य रूपमृषभो बलायकर्णाभ्याग्रश्रोत्राममृतम् ग्रहाभ्याम् यवानबर्हिर्भृविगेसाराणि कर्कन्धो यज्ञे मधुसारगम् मुखात् आत्मन्नुपस्थेन वृकस्य लोममुखे श्मश्रूणि नव्या अघ्रलोमा
केशानशीर्षण्यसेश्रियैशिखाशिग्रहस्यलोमत्तिशीरिन्द्रियाणि अङ्गान्यात्मन् विषजातदस्मिनात्मानमङ्गैः समाधात् सरस्वती इन्द्रस्य रूपज्ञशतमानमायुश्चन्द्रेण ज्योतिरमृतम् दधानाः सरस्वतीयोऽन्याम् गर्भामन्तरश्विभ्याम् पत्नी सुश्रेतम् विभक्ति अपाग्नरसेन वरो नो न साम्नेन्द्रग्रश्रियै जनयन् नप्सुराजा तेजःपशोनाग्निहविरिन्द्रियावत्परिश्रुतापयासारघम् मधु अश्विभ्याम् दुग्धम् विषजा सरस्वत्या सुतासुताभ्यामृतः सोमयिन्दुः क्षत्रस्य नाभीरसि क्षत्रस्य योनीरसि मात्वाहिज्ञसीयन्मामाहिज्ञसीः निशासादधृतौ रातो वरुणः पस्त्या स्वा साम्राज्याय सुक्रतुः मृत्योपाहि विद्योत्पाहि देवस्य त्वा सवितः प्रसवेऽश्विनाद्बाहुभ्याम् ओष्णाहस्ताभ्याम् अश्विनाद्भैषज्येन तेजसे ब्रह्मवर्चसा याभिषिञ्चामि सरस्वत्यै भैषज्येन वीर्या आयान्नाद्या आयाभिषिञ्चामि इन्द्रस्येन्द्रियेण बलाय श्रियैयसेभिषिञ्चामि कोऽसिकतमोऽसि कस्मै यत्नाकायत्वा शुश्लोकसुमङ्गलसत्याराजन् शिरो मे श्रीयर्यसो मुखम् त्युषिकेशाश्च श्मश्रूणि राजा मे प्राणो अमृतज्ञे सन्दाचक्षुर्विराश्रोत्रम् जिह्वा मे भद्रम् वाम् महो मनो मन्यस्वराड्भामाः मोदा प्रमोदा अङ्गुलीरङ्गानि मित्रम् मे सहाः बाहू मे बलमिन्द्रियज्ञहस्तौ मे कर्म वीर्यम् आत्मा क्षत्रमुरो मम पृष्ठीयन्मे राष्ट्रमुदरमग्निसोग्रीवाश्च श्रोणी ऊरु आरत्नीजानूनी विसोमेऽङ्गानि सर्वताः नाभिर्म् मे चित्तम् विज्ञानम् वायुन्मे पाचितिर्भसत् आनन्दनन्दा आण्डो मे भगः सौभाग्यम् वसाः जङ्घाभ्याम् पद्भ्याम् धर्मोऽस्मि विशिराजा प्रतिष्ठितः प्रतिक्षत्रे प्रतितिष्ठामि राष्ट्रे प्रत्यस्वेषु प्रतितिष्ठामि गोषु प्रत्यङ्गेषु प्रतितिष्ठाम्यात्मन् प्रतिप्राणेषु प्रतितिष्ठामि पृष्ठे प्रतिद्यावा पृथिव्या प्रतितिष्ठामि यज्ञे त्रया देवायेकादशस्त्रयस्त्रिज्ञसासुराधसः बृहस्पति पुरोहिता देवस्य सवितुः सवे देवा देवैरवन्तु मा प्रथमा द्वितीयैस्तृतीयाः सत्येन सत्यै यज्ञेन यज्ञो यजुर्भिर्यजोऽग्नेषि सामाभिः सामान्यग्भिर्यचः पुरोणुवाक्याभिः पुरोणुवाक्यायाज्याभिर्याज्यावषट्कारैः वषट्कारा आहूतिभिराहूतयो मे कामान् समर्थयन्तु भूस्वाहा लोमानि प्रयजन्ममत्त्वम् मानतिरागतिः माग्सम्मगुपानतिर्वस्वस्थीमज्जामानतिः ॐ इति एकविंशोऽध्यायः